परमात्मने नमः अथ दशमोऽध्यायः श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमम् वचः यत्तेऽहम् प्रीयमाणाय वक्ष्याभिहितकाम्यया न मे विदुः सुरगणा प्रभवम् न महर्षयः अहमादिर्हि देवानाम् महर्षीणाम् च सर्वशः व्योमामशमनालिम् च वेत्तिलोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैप्रमुच्यते बुद्धिर्न्यानमसम्मोहक्षमा सत्यम् दमः शमः सुखम् दुःखम् भवो भावो भयम् भयमेव वयं च अहिंसा समतातुष्टित्तपोदानम् यशो यशः भवन्ति भावा भूतानाम् मत्त एव पृथग्विधा महर्षयः सप्तपूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषाम् लोक इमा प्रजाः एताम् विभूतिम् योगम् च मम योगे इतत्त्वतः सोऽम् तेन योगेन युज्यते नात्र संशयः अहम् सर्वस्य प्रभो मत्तत्सर्वम् प्रवर्तते इति मत्वा भजन्ते माम् बुधा भावसमन्विता मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परम् कथयन्तश्च शमाम् नित्यम् तुष्यन्ति च रमन्ति च येषाम् सततयुक्तानाम् भजताम् प्रीतिपूर्वकम् ददामि बुद्धियोगम् तम् येन मामुपयान्ति ते तेषामेवानुकम् पार्थम् अहमज्ञानजम् तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता अर्जुन उवाच परम् ब्रह्म परम् धाम पवित्रम् परमम् भवान् पुरुषम् शाश्वतम् दिव्यम् आदिदेवमयम् विभुम् आहुस्त्वा पृषयः सर्वे देवर्शिरनारदस्तथा असितो देवलो या स्वयम् चैव ब्रवीषि मे सर्वमेतदृतम् मन्ये यन्माम् वदसि केशव न हि ते भगवन्व्यक्तिम् विदुर्देवानदानवाः स्वयमेवात्मनात्मानम् वे वेत्थत्वम् पुरुषोत्तम भूतभावनभूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्याह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमांस्त्वम् व्याप्यतिष्ठसि कथम् विद्यामहम् योगिन्स्त्वाम् सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्यायात्मविभूतयः प्राधान्यतः कुरुश्रेष्ठ नास्यन्तो विस्तरस्य मे अहमात्मा ग्राकेश सर्वभूताशयस्थितः अहमादिश्च मध्यम् च भूतानामन्त एव च आदित्यानामहम् विष्णु ज्योतिषाम् रविरंशुमान् मरीषिर्मरुतामस्मि नक्षत्राणामहं शशी वेदानाम् सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणाम् मनश्चास्मि भूतानामस्मि चेतना रुद्राणाम् शङ्करश्चास्मि वित्तेषो यक्ष वसूनाम् पावकश्चास्मि भेरुशिखरिणामहम् रोधसाम् च मुख्यम् माम् वृद्धि पार्थबृहस्पतिम् स्कन्द सरसामस्मि सागरः महर्षीणाम् भृगुरहम् गिरामस्म्येकमक्षरम् यज्ञानाम् जपयज्ञोऽस्मि स्थावराणाम् हिमालयः अशश्वत्थः सर्ववृक्षाणाम् देवर्षीणाम् च नारदः गन्धर्वाणाम् चित्ररथः सिद्धानाम् कपिलो मुनिः उच्चैश्रवः सुरश्वानाम् विद्धि अमृतोद्भवम् ऐरावतम् गजेन्द्राणाम् नराणाम् आयुधानामहं वज्रम् धेनूनामस्मिकामधु रजतश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मिनागानाम् वरुणो यादसामहम् पितॄणामर्यमाचास्मि यमः संयमतामहम् प्रह्लादश्चास्मि दैत्यानाम् कालः कलयतामहम् मृगाणाम् च मृगेन्द्रोऽहम् वैनतेयश्च पक्षिणाम् पनः पवतामस्मि रामः शस्त्रभृतामहम् जशाणाम् मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यम् चैवाहमर्जुन अध्यात्मविद्याविद्यानाम् वादः प्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च धाताहम् विश्वतोमुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यता कीर्तिः नारीणाम् स्मृतिर्नेधा द्रुतिक्षमा बृहत्साम तथासाम् नाम् गायत्री छन्दसामहम् मासानाम् मार्गशीर्षोऽहम् ऋतूनाम् कुसुमाकरः यूत चलयताेजस्तेजस्वीनाहम जम व्यवसायस् सम सत्मतामहम वृश्णीना वासुदेवस्डवाना धनंजय मुनीम्यहम्यास कवीना मुशना कवि दण्डोदमयतामस्मीतिरस्मि जिगीषणाम् मौनम् चैवास्मि गुहानाम् ज्ञानम् ज्ञानवतामहम् यच्चापि सर्वभूतानाम् बीजम् तदहमर्जुन न तदस्ति विना भूतम् चराचरम् नान्तोऽस्ति मम दिव्यानाम् विभूतीनाम् परन्तप एष तु देशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वम् श्रीमदुर्जितमेव वा तत्तदेवावगच्छत्वम् मम तेजंशसम्भवम् अथवा बगुनैतेन किम् ज्ञातेन तवार्जुन विष्टभ्याहमिदम् कृत्स्नम् एकांशे हसिको जगत् हरि ओम् तदस्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः श्रीकृष्णार्पणमस्तु हरे नमः हरे नमः हरे नमः